ॐ लक्ष्मीदेवे नमः आपण करत आहात महालक्ष्मी अष्टक इंद्र उवाच नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपाप हरे देवि महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते अत्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजययोगशम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं य पठे नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यम् महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना शुभा